ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तत् स्मरामः एकवारं। तत्र गतः पाठः चतुर्थः पाठः अस्माकं प्रवृत्तः सर्वसमासान्तप्रकरणस्य। सर्वसमासान्तप्रकरणे अस्मिन् अचतुरविचतुरसुचतुर इति सुदीर्घं सूत्रम् अस्माभिः अच् इति समासान्तप्रत्ययविधायकं गतपाठे आरब्धं वर्तते। तत्र कानिचन उदाहरणानि पठितानि, कानिचन उदाहरणानि पठनीयानि वर्तन्ते। पठितेषु उदाहरणेषु तत्र अचतुरः, विचतुरः, सुचतुरः इति उदाहरणत्रयमादौ पठितं। ततः परं त्र्युपाभ्यां चतुरो जिष्यते इति वार्तिकं पठितं। तस्य उदाहरणद्वयं त्रिचतुराः, उपचतुराः इति। ततः अग्रे महाभाष्यस्य वचनमादाय ग्रन्थकारेण उक्तं, नाम एतच्छब्दत्रयात् परम् 11 शब्दाः द्वन्द्वाः वर्तन्ते इति। अतः स्त्रीपुंसौ धेन्वनडुहौ ऋक्सामे वाङ्मनसे अक्षिभ्रुवं दारगवम् इति एतावन्ति रूपाणि अस्माभिः दृष्टानि। दारगवम् इत्यत्र विशिष्टा काचित् चर्चा अपि कृता। इतरेतरयोगपक्षीया तत्र इतरेतरयोगपक्षे तत्र कश्चन विचारः ग्रन्थकारस्यापि ज्ञातः, अस्माकमपि विप्रतिपत्तिः तत्र प्रकटिता। आम्, अग्रिमः शब्दः सूत्रे दृश्यते ऊर्वष्ठीव इति। मूलसूत्रम् अपि पश्यन्तः भवामः। ततः उदाहरणानां ग्रहणं कृत्वा तेषां सिद्धिम् अपि कुर्वन्तः अग्रे गच्छामः। ऊर्वष्ठीवम् ऊर्वष्ठीवम् इत्यत्र कथं विग्रहः कर्तव्यः इति चेत् तत्र ऊरू च अष्ठीवन्तौ च ऊर्वष्ठीवम् इति। ऊरू इति शब्दस्य अर्थम् अपि ज्ञास्यामः। अष्ठीवन्तौ इत्यस्यापि पदस्य अर्थं ज्ञास्यामः। तत्र लौकिकविग्रहः ऊरू च अष्ठीवन्तौ च इति। अलौकिकविग्रहः ऊरू औ अष्ठीवत् औ, एवं रीत्या। समासः चार्थे द्वन्द्वः, प्रातिपदिकसंज्ञा सुबुलुक्। ऊरू अष्ठीवत्, अष्ठीवन्तौ इत्यत्र अष्ठीवत् इति मूलप्रातिपदिकम्। अतः ऊरू अष्ठीवत् यणसन्धिः भवति। ऊर्वष्ठीवत्। ततः परं कथयति व्याख्याता, प्राण्यङ्गत्वात् एकत्वम् इति। द्वन्द्वश्च प्राणितूर्यसेनाङ्गानां यथा पाणिपादम् इत्यत्र पठितं तद्वद् अत्रापि एकत्वं भवति इत्यर्थः। उदाहरणगत शब्दद्वयस्य अर्थं कथयति। ऊरू सक्थिनी इति। जङ्घे इत्यर्थः। ऊरू सक्थिनी अष्ठीवन्तौ जानुनी इति। तत्र ऊरुः अर्थात् तत्र जानुतः आरभ्य कटिभागं यावत् तत्र शरीरस्य भागविशेषः यः भवति उपरि, सः भागः
ऊरुः इत्युच्यते। जानु तु प्रसिद्धम् अस्ति एव, भवन्तः जानन्ति एव। अतः जानुनः अपरं नाम किं वर्तते? अष्ठीवत् इति। तत्रापि अष्ठीवान्, अष्ठीवन्तौ, अष्ठीवन्तः एवं रीत्या प्रयोगाः भवन्ति। अष्ठीवत् इति शब्दः पुल्लिङ्गे। जानुनः अर्थे अग्रे कथयति। सक्थि क्लीबे पुमान् ऊरुः इति। सक्थि इति शब्दः नपुंसकलिङ्गे भवति, ऊरु इति शब्दस्तु पुंलिङ्गे भवति इति। अग्रे कथयति। जानूरूपर्वाष्ठीवदस्त्रियाम् इति अमरः। अत्र अमरकोशस्य अस्यां पङ्क्तौ अष्ठीवत् इति शब्दः अपि पठितः। अस्त्रियाम् इत्युक्तं, नाम स्त्रीलिङ्गे न भवति। स्त्रीलिङ्गे नास्ति तर्हि अवशिष्टलिङ्गद्वये तु भवति इत्यर्थः। अतः पुल्लिङ्गे अत्र विग्रहे गृहीतः वर्तते अष्ठीवत् इति शब्दः। व्याख्यात्र अष्ठीवन्तौ इति उक्त्वा, नपुंसकलिङ्गं यदि स्यात् तर्हि तु एवं रीत्या रूपाणि न स्यात्। तर्हि तु द्विवचने अष्ठीवती इति स्यात्। जगत् जगती इतिवत् अष्ठीवत् अष्ठीवती इति स्यात्। अस्तु, आम्, तर्हि ऊर्वष्ठीवत् ततः परं समासान्तः अच् प्रत्ययः अचतुर विचतुर इत्यनेन निपात्यते। अतः ऊर्वष्ठीवत् इत्यवस्थायां तत्र अग्रे कश्चन विचारः उच्यते एतत् शब्दसम्बद्धविषयकः। व्याख्यातारं पश्यन्तु। ननु अडित्वात् अनान्तत्वाच्च कथन्ति लोपः? कस्यां स्थितौ वयं स्मः तत्र अवधानं कुर्वन्तु। ऊर्वष्ठीवत् समासान्तः अप्रत्ययः अ इति। तर्हि अत्र अष्ठीवत् इत्यत्र यः टिभागः अस्ति, अत् इति रूपेण यः श्रूयमाणः वर्तते, तस्य टिभागस्य लोपात् परम् अष्ठीव इति शब्दः सिद्धः भविष्यति। ततः सु, ततः अम्, ततः पूर्वरूपम् अष्ठीवम् इति। परन्तु तत्र अत् इति टिलोपः कथं न खलु प्राप्यमाणं वर्तते। प्राप्यमाणः अस्ति सः लोपः। तत्र टि लोपविधिद्वयं यद् अस्ति प्रसिद्धं, तस्य अप्राप्तिः वर्तते इति कथयन्नस्ति। किम्? अडित्वात् नान्तत्वाच्च अनान्तत्वाच्च टेः इति एकं सूत्रम् अस्ति। तेन डिति परतः टेः लोपः क्रियते। अपरं सूत्रं वर्तते नस्तद्धिते, अस्माभिः पठितं वर्तते अव्ययीभावसमासप्रकरणे। तेनापि तद्धिते परे नान्तस्य तत्र शब्दस्य अथवा नान्तस्य प्रातिपदिकस्य टेः लोपः क्रियते। अत्र यः अच् निपातितः सः अच् तु डित् नास्ति, डित् अपि नास्ति। किञ्च अस्तु, डितः यत्र परतः न भवन्ति तदर्थं नस्तद्धिते इति उच्यते। परन्तु तस्य कृते यस्मात् परतः कश्चन प्रत्ययः समासान्तादिः भवति, सः तस्य एव तत्र टेः लोपं कर्तुं शक्नोति यः शब्दः नान्तः भवति। तर्हि प्रकृते अष्ठीवत् इति ऊर्वष्ठीवत् इति शब्दः नकारान्तः अपि नास्ति। अतः स्थितिद्वये अपि प्रकृते तत्र क्लेशः अस्ति। टेः इत्यनेन अपि टिलोपः न प्राप्नोति, किञ्च नस्तद्धिते इत्यनेन अपि टिलोपः न प्राप्नोति। अतः तत्र आह, किम् आह? मूले पश्यन्तु, निपातनात् टिलोपः इति। अतः एव निपातनात् टिलोपः
क्रियते। नाम यथा अत्र अच् निपातितः तद्वत् टिलोपः अपि निपात्यते। मूले उक्तं खलु निपातनात् टिलोपः। नाम सूत्रे नाम इमे शब्दाः निपात्यमानाः वर्तन्ते। सिद्धानां शब्दानां यथावत् पाठः निपातनं भवति। अतः प्रकृते अपि सूत्रे निपातनवशादेव तत्र अत् इति यः टिभागः वर्तते अष्ठीवत् अथवा ऊर्वष्ठीवत् इत्यत्र तस्य अत् इति टिभागस्य लोपः भवति। अतः तत्र ऊर्वष्ठीव मेलनेन ऊर्वष्ठीव इति द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन एकवद्भावस्तु उक्तः एव। ततः समाहारद्वन्द्वे तत्र सुप्रत्ययः समाहारद्वन्द्वस्तु कृतः एव अस्ति। नाम समाहारद्वन्द्वत्वात् नपुंसकत्वं सुप्रत्ययः तस्य स्थाने अं पूर्वरूपं तत्र ऊर्वष्ठीवम् इति प्रयोगः भवति इति। समीचीनम्। अग्रिमं प्रयोगं पश्यन्तु। एषः शब्दः चर्चितः। किमुक्तं मूले अथवा सूत्रे अग्रिमः शब्दः कः अस्ति? पदष्ठीव इति शब्दः वर्तते। पदष्ठीव इति तस्य विग्रहं कृत्वा प्रदर्शयति व्याख्याता। पादौ च अष्ठीवन्तौ च। समीचीनम्। इति द्वन्द्वात् अच् पादौ च पूर्वदेव यथा पूर्वमस्माभिः विग्रहः समासः अलौकिकविग्रहः सर्वं कृतं तद्वदत्रापि। अतः पाद औ अष्ठीवत् औ इति अलौकिकविग्रहः समासः चार्थे द्वन्द्वः इत्यनेन प्रातिपदिकसंज्ञा सुबुलुक्। अतः तत्र पाद अष्ठीवत् इति लभ्यते। ततः सवर्णदीर्घः क्रियते पादावष्ठीवत्। सवर्णदीर्घादपि पूर्वं तत्र कश्चन विषयः वक्ष्यते। पाद अष्ठीवत् इति अत्रैव तिष्ठामः सद्यः। ततः किं कथयति व्याख्याता? द्वन्द्वात् अच् अस्तु। नाम अत्र द्वन्द्वसमासानन्तरं सूत्रे निपातनवशात् अच् प्रत्ययः क्रियते। पाद अष्ठीवत् अग्रे कथयति प्राण्यङ्गत्वात् एकत्वम् इति। समीचीनं। तर्हि द्वन्द्वश्च प्राणितूर्यसेनाङ्गानाम् इत्यनेन सूत्रेण इत्यर्थः। एकत्वं भविष्यति। अतः समाहारद्वन्द्वः ततः सु तस्य अं पूर्वरूपादिकं सर्वं भविष्यति। परन्तु अत्र एकः विषयः। प्रयोगः पादष्ठीवम् इति नापेक्षितः, पादाष्ठीवम् इति नापेक्षितः। प्रयोगः कः अपेक्षितः? पदष्ठीवम् इति अपेक्षितः। तदर्थं तत्र कश्चन विषयः काञ्चित आशङ्काम् उपस्थाप्य तस्य परिहारः अग्रे उच्यमानः अस्ति व्याख्यात्रा। कथयति ननु अभत्वात् कथमिह पादशब्दस्य पद्भावः इत्यत आह। नाम पादः पत् इत्यादि पादशब्दस्य स्थाने पद इति आदेशरूपं विधानं वर्तते। तदर्थं पादशब्दस्य भसंज्ञा अपेक्षिता भवति यचिभम् इत्यनेन। तर्हि प्रकृते पादशब्दात् परः तत्र अष्ठीवत् इति शब्दः वर्तते। सः तु प्रत्ययत्वं न भजते। अजादित्वं तस्य वर्तते, परन्तु अजादौ सति स्वादित्वं नास्ति। स्वादौ परतः एव तत्रापि कीदृशे स्वादौ परतः यः अजादिः वर्तते, यः यकारादिः वा वर्तते, ततः प्राक्तनस्य भसंज्ञा भवति। अतः प्रकृते भसंज्ञा न भवति। पाद इत्यस्य भसंज्ञा नास्ति। तर्हि पाद इति शब्दस्य स्थाने पदादेशोऽपि न स्यात्, पद्भावः तस्य न स्यात् इत्यत आह। मूले आह। किम् आह? पश्यन्तु। निपातनात् इति मूले उक्तं। निपातनात् पादशब्दस्य पदभावः। अतः एव निपातनं कृतं। यत् सूत्रैः अन्यथा पृथक् पृथक् एकमेकं सूत्रं लेखनीयं स्यात्, तेन गौरवं स्यात्। अतः एते शब्दाः तत्र सूत्रकारेण साक्षात् सूत्रे निपातिताः। एवं खलु?
अतः पद्भावः यदा जातः तदा पद् अष्ठीवत्, एवं खलु। पत् इत्यत्र तकारस्य दकारः, पद् अष्ठीवत्, पदष्ठीवत् अ तिलोपः अपि निपात्यते खलु। अष्ठीव अ पदष्ठीव अ पदष्ठीव सु अं पूर्वरूपं पदष्ठीवम् इति प्रयोगः सिद्ध्यति। सूत्रे अग्रिमं शब्दं पश्यामः। कः शब्दः वर्तते अग्रिमः इति चेत् नक्तन् दिव इति। मूले यदि पश्यन्ति भवन्तः, नक्तन् दिव इति शब्दमादाय नक्तन् दिवम् इति प्रयोगः अस्माभिः साधनीयः वर्तते। तत्र नक्तन् दिव इत्यस्य, नक्तन् दिवम् इत्यस्य द्वन्द्वघटितपदस्य विग्रहः कथं कर्तव्यः इति चेत् नक्तञ्च दिवाच इति लौकिकविग्रहः। अलौकिकविग्रहः अपि अलौकिकविग्रहः भवति नक्त दिवा। तत्र विभक्तिः आयाति, परन्तु अव्ययत्वम् अनयोः उभयोः वर्तते। अतः अव्ययत्वादेव अव्ययादाप्सुपः इत्यनेन लोपः भवति, विभक्तेः लोपः भवति। विग्रहवेलायामेव अस्तु। कथयति व्याख्याता, नक्तम् इति मान्तम् अव्ययम् इति। नाम नक्तम् इति यद् वर्तते प्रकृते तद् अव्ययं वर्तते, मकारान्तम् अव्ययं वर्तते। तर्हि अलौकिकविग्रहे नक्त इति न वक्तव्यं, नक्तम् इत्येव वक्तव्यं। कुतः? तस्मिन् मकारः स्वाभाव्येन एव वर्तते, एवं खलु। नक्तं दिवा इत्येव तत्र अलौकिकविग्रहे वक्तव्यम्। अस्तु, अग्रे कथयति, दिवा इति आकारान्तम् अव्ययम्, उभयमपि अव्ययमेव वर्तते इदम्। अग्रे कथयति, नक्तन् दिवा इति द्वन्द्वात् अच्। प्रकृते द्वन्द्वः क्रियते, चार्थे द्वन्द्वः, अथ नक्तन् दिवा इत्यस्मात् द्वन्द्वात् अच्। नक्तन् दिवा अ, ततः कथयति यस्येति चेति आकारलोपः। नक्तन् दिवा इत्यत्र वकारोत्तरवर्तीयः आकारः, तस्य भत्वम् अस्ति, भत्वात् यस्येति चैत्यस्य प्रवृत्तिः भवति, अतः लोपः। किम् अवशिष्यते? नक्तम् दिव। नक्तम् इत्यत्र यः मकारः वर्तते अव्ययस्य, तस्य स्थाने अनुस्वारः, परसवर्णत्वाच्च नकारः लभ्यते। अतः नक्तन् दिव, नक्तन् दिव इति लभ्यते। तत्र तर्हि समासान्तः अच् प्रत्ययः कृतः एव वर्तते। तर्हि दिवा इत्यत्र आकारस्यापि लोपः कृतः एव अस्ति, अतः नक्तन् दिव इति आयाति। नक्तन् दिव इति अवस्थायां तत्र सुप्रत्ययः, सुस्थाने अम् पूर्वरूपं नक्तन् दिवम् इति प्रयोगः तत्र सिद्ध्यति। समीचीनं। अत्र नक्तन् दिवस् इति शब्दात् सुप्रत्ययः खलु आयाति। तत्र या युक्तिः व्याख्यात्रा दर्श्यते अग्रे सिद्धेः, तत्र मम काचित् विप्रतिपत्तिः अस्ति, शङ्का अस्ति। शङ्का किं, स्पष्टता अपि अस्ति, विप्रतिपत्तिः तु अस्ति एव। परन्तु आदौ अत्र अहमेव कथयामि। अस्माभिः अहश्च रात्रिश्च इत्यत्र जातिरप्राणिनाम् इत्यनेन सूत्रेण एकवद्भावः उच्यते, समाहारत्वम् उच्यते, ततः नपुंसकलिङ्गत्वम् उच्यते, ततः सुस्थाने अं भवति। तत्र नैव, अहोरात्रः इत्यत्र तु रात्रान्हाः पुंसि इत्यनेन पुंलिङ्गत्वं भवति।
यद्यपि तत्र प्राप्यमाणं भवति जातिरप्राणिनाम् इति एकवद्भावोत्तरं तत्र नाम समाहारे तत्र एकवद्भावश्चेत् समाहारे एव इति तत्र व्यवस्था प्राप्यमाणा भवति। समाहारे अपि तत्र सनपुंसकमित्यनेन नपुंसकत्वं प्राप्यमाणं भवति। परन्तु रात्राह्नाः पुंसि इति तदपि प्रबाध्ये प्रवर्तते। अहोरात्रः इति प्रयोगः सिद्ध्यति। तत् किमर्थं स्मारयन्नस्मि अहम् अत्र, अहः रात्रिः च इति यथा तत्र शब्दद्वयं वर्तते, तद्वद् अत्रापि शब्दद्वयं यद् वर्तते तयोः अपि अर्थसमानता काचित् वर्तते। दिवा अर्थात् अहः, अथवा कालवाचकः एव कश्चन शब्दः वर्तते यथा अहः इति वर्तते। ततः नक्तं, तत्र रात्रिः इति शब्दस्य यः अर्थः स एव अर्थः प्रकृते नक्तम् इत्यस्य कृते अपि वर्तते। अतः अत्र जातिरप्राणिनाम् इत्यनेन द्रव्यवाचकयोः अनयोः द्वयोः दिवा अपि च नक्त अथवा नक्तम् अपि च दिवा अनयोः एकवद्भावः समाहारः नपुंसकत्वञ्च वक्तुं शक्यते। नक्तं दिवम् इति प्रयोगः आगच्छत्येव। द्रव्यवाचकत्वं तु कालवाचकत्वात्, कालवाचकत्वम् अनयोः वर्तते इति कृत्वा द्रव्यवाचकत्वं तत्र वक्तव्यम् इति, एवं खलु। यदा अप्राणिनाम् इत्यत्र तत्र द्रव्यवाचकानाम् एव इदं भवति इत्युक्तं खलु। तत्र गुणवाचकानां क्रियावाचकानां वा न भवति इति तत्र अस्माभिः पठितं वर्तते। अतः अत्रापि एकत्वं समाहारः, ततः च सु अं नपुंसकत्वं च भवति सनपुंसकम् इत्यनेन सु अम् अपि च नक्तं दिवम् इति प्रयोगः सिद्ध्यति। किमर्थम् एतत् उक्तवान्? व्याख्यात्रा या उक्तिः अत्र उच्यमाना वर्तते तस्याम् उक्तौ बलं नास्ति इति मम भाति। अग्रे भवन्तः अपि कथयिष्यन्ति। मया यदि अत्र असमीचीनं प्रतिपाद्यमानं वर्तते अथवा मम शङ्का यदि समीचीना नास्ति तर्हि भवन्तः अपि तत्र मम कृते अवश्यं बोधयितुं शक्नुवन्ति। किमुच्यते अग्रे व्याख्यात्रा पश्यन्तु। सः यस्येति च इति आकारलोपः एतावत्पर्यन्तम् आगतः। का स्थितिः जाता? नक्तं दिव नक्तं दिव। ततः अनन्तरं कथयन्नस्ति अव्ययीभावश्च इति अव्ययत्वं कथं भोः? अव्ययीभावश्च नाम अव्ययीभावसमासनिष्पन्नः यः शब्दः तस्य अव्ययत्वं भवति। यथा अस्माभिः अव्ययीभावप्रकरणे पठितमेव, एवं खलु। अव्ययप्रकरणस्थस्य तत्र सूत्रस्य स्मारणं ग्रन्थकारेण मूले एव कारितमासीत्। अव्ययीभावश्च तच्च प्रथमाध्याये प्रथमे पादे सूत्रकारेण पठितं। स्वरादिनिपातमव्ययं तद्धितश्च सर्वविभक्तिः, तस्मिन्नेव क्रमे अग्रे अव्ययीभावश्च इति आयाति। अत्र नक्तं दिवम् इत्यत्र अस्माभिः अव्ययीभावसमासः एव नाश्रितः, तर्हि तस्य अव्ययीभावत्वम् एव कुतः? अव्ययीभावत्वम् अपि कुतः? अस्माभिः तु भाष्यकारेण साक्षादेव उक्तं ततः एकादश द्वन्द्वाः इति, न वा? अतः द्वन्द्वसमासः अत्र वर्तते। द्वन्द्वघटितपदस्य अव्ययीभावश्च इत्यनेन अव्ययत्वं कथं भवितुम् अर्हति? न खलु भवितुम् अर्हति। अव्ययीभावः इति तु अव्ययानाम् एव तत्र अव्ययसंज्ञां विधत्ते। अतः इतः आरभ्य यः विचारः उक्तः सः सङ्गतः नास्ति व्याख्यायाम् इति मम मतिः। पुनः कथयति नपुंसकत्वञ्च,
अव्ययीभावश्च इति अन्यदपि एकं सूत्रं वर्तते खलु, तेन सूत्रेण अस्य नपुंसकत्वमपि भवति। यदा अव्ययीभावत्वमेव नास्ति तर्हि तस्य नपुंसकत्वमपि कुतः अव्ययीभावश्च इत्यनेन सूत्रेण। ततः पुनः कथयन् अस्ति नाव्ययीभावादतोऽन्त्वपञ्चम्याः इत्यनेन अम्भावः, यथा अस्माभिः अपदिशम् अधिगोपम् इत्यादिषु प्रयोगेषु कृतं तद्वत्। अतः एवं कथयन् अस्ति, तदिदं न युज्यते न वा। यतः अव्ययीभावसमासः एव नास्ति तर्हि तदाश्रितानि इमानि सर्वाणि कार्याणि अपि न अत्र भवन्ति। अतः मया अत्र चिन्त्यते तदेव जातिरप्राणिनाम् इत्यनेन एकवद्भावः एव अत्र युक्तः। एकवद्भावात् परं प्रकृते तदेव समाहारः उच्यते। एकवद्भावः समाहारे एव भवति इति नियमः अस्माभिः तत्र नाम समाहारे एव एकवद्भावः इति नियमः द्वन्द्वश्च प्राणिदूरसेनाङ्गानाम् इत्यत्र मूले एव पठितः। समीचीनं। नाम इतः आरभ्य यानि एकवद्भावसूत्राणि वर्तन्ते तत्र एषः नियमः ज्ञातव्यः इति। अतः समाहारत्वम् अस्य भवति इति कृत्वा इति नियमज्ञापनेन समाहारे तत्र अस्य नपुंसकत्वमपि भवत्येव। सनपुंसकम् इत्यनेन नपुंसकत्वात् सूयः प्रत्ययः आयाति, तस्य स्थाने अं पूर्वरूपं तत्र नक्तं दिवम् इति प्रयोगः सिद्ध्यति एव खलु। अतः किमर्थम् एतावत् शीर्षासनं कर्तव्यं? साक्षात् तत्र असङ्गतिः इत्येव प्रतीयते, तथापि एतादृश द्वन्द्वे अव्ययीभावस्य अध्यारोपव्यवस्था क्वचित् अस्ति यदि मया एतावता न पठिता, सर्वेपि समासाः अस्माभिः एतावत्पर्यन्तं पठिताः वर्तन्ते, तत्र तु न पठितम्। अग्रे अस्ति वा न वा, यावत् मम स्वाध्यायः तावत् न स्मर्यते मया, तादृशी व्यवस्था मया काचित् पठिता स्यात्। यदि तथा कश्चन विशेषः स्यात् तर्हि मूले एव अत्र उच्यते स्म, महाभाष्यकारादिभिः अपि बोध्यते स्म। अतः अत्र किञ्चित् भवन्तः अवधानं कुर्वन्तु। यदि अत्र सङ्गतिः काचित् भासेत तर्हि अवश्यं मम कृते अपि सूचयन्तु, अहम् उपकृतः स्याम्। अपि च विषयः अन्यः एषः। आधुनिकैः अन्यैः टीकाकर्तृभिः एषः विषयः यथावत् स्वीकृतः वर्तते। हिंदी टीका व्याख्याता एकः अस्ति प्रसिद्धः गोपालदत्तपाण्डे महोदयः, सः अपि एवमेव अव्ययीभावत्वात् तत्र अग्रिमां व्युत्पत्तिं कथयन् अस्ति। गोविन्दाचार्यः इति हिंदी टीकाकारः वर्तते, सः अपि स्वकीयग्रन्थे एवमेव अत्रत्यम् अनुकरणं कृत्वा एव लिखन् अस्ति। अतः तदिदन्न भाति सम्यक् इति अस्ति मम विचारः। अग्रे भवन्तः अपि पश्यन्तु। अस्तु, एवं तर्हि नक्तं दिवम् इति प्रयोगः सिद्धः भवति। मम मते तु जातिरप्राणिनाम् इत्यादिना एकवद्भावे समाहारे नपुंसकत्वे च सिद्ध्यति। अव्ययीभावकल्पना तत्र अनुचिता इति। अस्तु, अग्रे कथयति। एषः शब्दः, इदं पदं सिद्धं किं नक्तं दिवम् इति। अग्रिमः शब्दः सूत्रे कः वर्तते तत्र पश्यामः। यदि रात्रिन्दिव इति शब्दः वर्तते, रात्रिन्दिव इत्यत्रापि द्वन्द्वः एव वर्तते। कथं विग्रहः तत्र? रात्रौ च दिवा च। समीचीनम्। अलौकिकविग्रहः रात्रि ङि दिवा। दिवा इति अव्ययं वर्तते, आकारान्तम् इत्युक्तम् एव। एवं खलु। व्याख्याता कथयति मान्तत्वमिति। मूले उक्तं, मूले पश्यन्तु किमुक्तं। रात्रौ च दिवा च रात्रिन् दिवं
रात्रेः मान्तत्वं निपात्यते इति। नाम रात्रिशब्दः यः वर्तते तस्य मकारान्तत्वं सूत्रे निपात्यते। यद्यपि रात्रिशब्दः मकारान्तः नास्ति, मवर्णान्तः नास्ति, रात्रिशब्दस्तु तत्र इकारान्तः वर्तते स्त्रीलिङ्गे। इकारान्तो वा ईकारान्तो वा भवति, तदस्माभिः स्त्रीप्रत्ययप्रकरणे पठितम् अस्ति। कृतिकारादक्तिनः इत्यादि वार्तिकपठनसमये रात्रिः इत्यपि भवति, रात्री इत्यपि भवति। अस्तु, तर्हि प्रकृते तु ह्रस्व इकारान्तः शब्दः यः रात्रि, तस्य एव मकारान्तत्वं म इति व्यञ्जनं यद् वर्तते मकारान्तत्वं निपात्यते। अस्तु, द्वन्द्वादिकं कृत्वा सुब्लुकी च रात्रि दिवा इति लभ्यते। ततः अग्रे कथयति, रात्रौ च दिवा च इति द्वन्द्वे कृते सुब्लुकी कृते रात्रेर्मान्तत्वं निपात्यते इत्यर्थः। एवं खलु। यस्येति चेति आकारलोपः, रात्रि दिवा इति। ततः कथयति अम्भावश्च, अत्रापि तदेव इङ्गितं कुर्वन् अस्ति, नाम अव्ययीभावः अस्ति। ततः प्रकृते न समासान्तप्रत्ययः भवति, आकारलोपः भवति। रात्रिदिव, रात्रिन्दिव, रात्रि इत्यस्य मकारान्तत्वमपि निपातितं खलु, मकारस्य अनुस्वारः मोनुस्वारः इत्यनेन रात्रिं दिव। ततः परसवर्णः, अनुस्वारस्य परसवर्णः रात्रिन् न वर्णः मध्ये आगच्छति, रात्रिन् दिव इति आयाति। तर्हि तद् अम्भावः इति वचनेन तदेव स्मारयन्नस्ति, पुनः कथयन्नस्ति किं नाम अव्ययीभावः इत्यनेन अव्ययत्वं वर्तते। ततः तत्र नाव्ययीभावादतों तु पञ्चम्याः इत्यनेन तत्र अम्भावः वक्तव्यः इति, परन्तु तत्तु न युज्यते इति मया पूर्वमेव उक्तं वर्तते। अतः पूर्वं यथा अत्र एकवद्भावत्वात् समाहारत्वात् नपुंसकत्वं यत् मया प्रतिपादितं तत्रापि भवन्तः बुद्धिं कुर्वन्तु इति उच्यते। अस्तु, तर्हि अयं शब्दः अपि सिद्धः। अग्रिमं शब्दं पश्यामः। मूले अग्रिमः शब्दः कः वर्तते सूत्रे इति चेत् अहर्दिव इति शब्दः वर्तते। अहर्दिव इत्यत्र विग्रहः कथम् इति चेत् अहनि च दिवा च, एवं रीत्या विग्रहः अत्र ज्ञातव्यः। मूले एव उक्तं, पश्यन्तु, अहनि च दिवा च अहर्दिवम् इति। कथयति, व्याख्यातारम् अनुसरामः। द्वन्द्वे कृते सुब्लुकि अहनि च दिवा च इति तत्र लौकिकविग्रहः। अलौकिकविग्रहः अत्र भवति अहन् ङि सप्तम्यन्ततया अत्र विग्रहः क्रियमाणः वर्तते। अहन् ङि दिवा इति समासः, प्रातिपदिकसंज्ञा सुब्लुक्, अहन् दिवा इति कथयति। द्वन्द्वे कृते सुब्लुकि, अस्तु, सुब्लुक् कृतः अस्माभिः। अग्रे कथयति लुकालुप्ते प्रत्ययलक्षणं नेति, प्रत्ययलक्षणाभावात् रोसुपि इति रत्वम् इति। एवं खलु। लुकालुप्ते प्रकृते प्रत्ययलक्षणं न भवति, केन न लुमताङ्गस्य इति। एवं खलु। अतः प्रत्ययलक्षणाभावात् रोसुपि इति यत् सूत्रं वर्तते तेन सूत्रेण रत्वं भवति। नाम तदस्माभिः इदं सूत्रम् अस्माभिः पठितमस्ति पूर्वम्। अहन् इत्यस्य न इति वर्णस्य स्थाने ऋ इति भवति, तर्हि अहर् दिवा इति लभ्यते। ततः अच् प्रत्ययः अहर्दिवा अहर्दिवा इत्यवस्थायां यस्येति च इत्यनेन दिवा इत्यत्र वकारोत्तरवर्ती यः आकारः वर्तते तस्य लोपः भवति। अहर्दिव अहर्दिव इति तदेव अग्रे उक्तवान्, इत्याकारलोपः। अम्भावश्च, अत्रापि पुनः अव्ययीभावसमासं
इङ्गितीकुर्वन् कथयन् अस्ति। नाव्ययीभावादतों तु पञ्चम्याः इत्यनेन अम्भावः वर्तते इति। तत्तु न युज्यते इति अस्माकम् अभिमतं। यदि युक्तिः सङ्गतिः प्रदर्श्यते केनचित् तर्हि अस्माकम् अङ्गीकारे अपि विप्रतिपत्तिः नास्ति। भवतु नाम। अग्रे अत्र अस्ति कश्चन विचारः। किं कथयति? ननु अहन् शब्दार्थस्य दिवा शब्दार्थस्य च एकत्वात् साहित्याभावात् कथमिह द्वन्द्वः। समीचीनं शङ्क्यमानमस्ति खलु। नाम अहन् शब्दः यः वर्तते, दिवा च शब्दः यः वर्तते, तयोः एकः एव अर्थः खलु। समानार्थे एव उपयुज्यते एतद्द्वयमपि। अहः दिवा, अहः इत्यस्य तत्र भिन्नं द्रव्यं भजते, रात्रिः इति। प्रकृतौ अहन् अपि च दिवा इत्यस्य एकत्वात् साहित्याभावः। नाम प्रकृते मिथः साहित्याभावः वर्तते, एवं खलु। तर्हि अत्र द्वन्द्वः कथं? साहित्याभावः नाम सहचरितायाः चरितत्वस्य अभावः वर्तते इति। तर्हि प्रकृते द्वन्द्वसमासः कथम्? अग्रे कथयति, अहर्व्यक्तिभेदम् आदाय द्वन्द्वप्रसक्तावपि विरूपाणामपि समानार्थकानाम् इति एकशेषः दुर्वारः इत्यस्ति विषयः। यथा वक्रदण्डौ कुटिलदण्डौ, अनयोः मध्ये कस्यचित् तत्र एकशेषः विधीयते। तर्हि प्रकृते अपि विरूपाणामपि समानार्थकानाम् अहन् दिवा अनयोः तत्र विरूपत्वं वर्तते, अर्थस्तु समानः वर्तते। अतः विरूपाणाम् अपि समानार्थकानाम् इत्यनेन द्वन्द्वे प्रसक्ते तत्र एकशेषः स्यात्। एकशेषः यदि स्यात् तर्हि अहन् इत्यस्य शब्दस्य एव प्रयोगः स्यात् अथवा दिवा इत्यस्य एव शब्दस्य तत्र प्रयोगः स्यात्। उभयोः तु न स्यात्, एवं खलु। तर्हि कथम् अहर्दिवम् इत्यस्य शब्दस्य अर्थसङ्गतिः अथवा समाससङ्गतिः अत्र कर्तव्या वर्तते, एवं खलु। तत्सामान्येन भवन्तः एवमपि अवगन्तुं शक्नुवन्ति। पुत्रश्च पुत्रश्च पुत्रपुत्रौ इति न भवति खलु, एकशेषः भवति पुत्रौ इति। विरूपाणामपि यदि समानार्थः वर्तते तत्रापि एकशेषः भवति द्वन्द्वे प्रसक्ते। अतः अत्र कथं द्वन्द्वः इति आपत्तिः क्रियते, तावदेव। यदि तत्र सा नाम प्रकृते किमुक्तम्, एकत्वात् साहित्याभावात्, नाम कस्यचित् एकस्य पदार्थस्य केनचन भिन्नेन पदार्थेन यथा साहित्यं भवति, सहचरिता काचित् भवति, साहचर्यं यथा भवति, तद्वत् अत्र नास्ति। दिवसेन सह साहचर्यं कथं? रामस्य श्यामेन सह साहचर्यं वक्तुं शक्यते, अथवा दिवसस्य रात्र्या सह साहचर्यम् इति वक्तुं शक्यते। अतः तादृशः विषयः अत्र नान्तर्भवति। अतः विरूपाणामपि समानार्थकानाम् इति यद् वार्तिकम् अस्माभिः एकशेषप्रकरणे पठितं, तेन वार्तिकेन अत्र एकशेषः स्यादेव खलु इत्यत आह। नाम एतादृश तत्र पठितानां नियमानां सम्प्राप्तौ सत्याम् अत्र आह कथयति। किं कथयति? वीप्सायां द्वन्द्वो निपात्यते इति। प्रकृते वीप्सार्थे द्वन्द्वः निपात्यते।
अग्रे कथयति नित्यवीप्सयोः इति वीप्सायां द्विर्वचने कृते एकशेषं बाधित्वा द्वन्द्वः निपात्यते इत्यर्थः। समीचीनं। तत्र वीप्सा नाम यदा वयम् एकं विषयं तत्र वारद्वयम् उच्चारयामः अथवा पुनः पुनः कस्यचित् विषयस्य कथनस्य तत्र विवक्षा भवति, कथनस्य तत्र इच्छा भवति, सा वीप्सा इत्युच्यते। विशेषेण तु तत्र नित्यवीप्सयोः इति सूत्रपठनसन्दर्भे वीप्सा इति शब्दस्य अर्थः स्फुटतां यास्यति। कश्चन सामान्यः अर्थः अस्माभिः लक्षणेऽथम्भूत आख्यानभागवीप्सासु प्रतिपर्यनवः इति तत्रापि पठितः वर्तते। विशेषेण वयं तत्र नित्यवीप्सयोः इत्यत्र पठिष्यामः। सद्यः तु तत्र कञ्चन समानमेव विषयं वारद्वयं वक्तुं या इच्छा वर्तते सा वीप्सा भवति इति बुद्धौ स्थापयन्तु, उदाहरणस्य सरलतया अवगमनाय। अतः मूले किमुक्तं वीप्सायां द्वन्द्वः निपात्यते। अत्र यः द्वन्द्वः वर्तते सः निपातितः, यद्यपि सत्यम् एकशेषः अपि प्राप्तः, परन्तु एकशेषः न भवतु, अत्र द्वन्द्वः एव भवतु, परन्तु विशिष्टे कस्मिंश्चित् अर्थे भवतु इति चेत् वीप्सायाम्। तर्हि अग्रे किं कथयति मूले पश्यन्तु। अहनि अहनि इत्यर्थः। अहनि अहनि इति अर्थः तत्र अवगन्तव्यम्। नाम अहनि अहनि तत्र यथा श्लोकः अपि अस्ति, अहनि अहनि भूतानि गच्छन्ति इतः। यक्ष अपि च युधिष्ठिरयोः संवादे, नाम तथापि एषः तस्य अभिप्रायम् अहं कथयन् अस्मि श्लोकस्य। अहनि अहनि भूतानि इतः गच्छन्ति एतत् जगत् त्यक्त्वा, तथापि विद्यमानाः ये वर्तन्ते ते चिन्तयन्ति वयं तु न गमिष्यामः, वयं तु अत्र जीविष्यामः, अस्माकं तु सत्ता नित्या वर्तते इत्येव तत्र जगति महदाश्चर्यं वर्तते इति तस्य उत्तरं भवति युधिष्ठिरस्य तत्र। अतः वीप्सार्थे तत्र द्वन्द्वः प्रकृते निपात्यते। अतः अहर्दिवम् इति प्रयोगः तत्र सिद्ध्यति। अहनि अहनि इति वक्तुम् अहर्दिवम् इत्यस्य तत्र द्वन्द्वस्य प्रयोगः कर्तुं शक्यते। सिद्धिः तु उक्ता एव पूर्वं, रूपसिद्धिः अहर्दिवम् इत्यस्य। एवञ्च अयं कश्चन विशेषः अत्र उक्तः अस्य शब्दस्य विषये। अग्रिमं शब्दं प्रविशामः, अग्रिमं शब्दं पश्यामः। कः अग्रिमः शब्दः सूत्रे उक्तः इति चेत् सरजस। अहर्दिव सरजस इति उक्तः अग्रिमः शब्दः मूले। तत्र मूले कथयति किम्? सरजसमिति। सरजसमिति साकल्ये अव्ययी भावः। आम्, अत्र अव्ययी भावः अस्ति। अत्र अव्ययी भावः युज्यते। कथं युज्यते तद् वयं सर्वामपि रूपसिद्धिं यदा ज्ञास्यामः ततः स्वतः एव स्पष्टः भविष्यति। परन्तु गतेषु उदाहरणेषु तु व्याख्यात्रा यः अव्ययी भावः उक्तः सः तु न युज्यते। भवतु। एवं तर्हि व्याख्याता किं कथयति? रजः अपि अपरित्यज्य इति अश्वपदविग्रहः। अव्ययीभावे अश्वपदविग्रहाः भवन्ति।
नित्ये अव्ययी भावे नाम नित्ये अव्ययी भावे समासे सः विषयः अस्माभिः विस्तरेण पूर्वं पठितः अस्ति। एवं खलु तत्र कथयति रजः धूलिः। भवन्तः अव्ययं विभक्ति इत्यत्र साकल्यार्थस्य तत्र उदाहरणं स्मरेयुः इति अहं भावयामि। न स्मरन्ति चेत् स्मरन्तु। तत्र तृणमपि अपरित्यज्य सत्तृणम् अत्ति इति आसीत् खलु। तदुदाहरणं स्मरणे अस्ति, स्पष्टम् अस्ति। यदि अत्र तु तर्हि अवगन्तव्यम् इति किमपि नास्ति। अत्र तु विचारः स्वतैव स्पष्टतां प्राप्नोति। किमुक्तं रजः अपि अपरित्यज्य इति अश्वपदविग्रहः। अस्तु, रजः नाम अत्र धूलिः। अग्रे कथयति साकल्ये सः शब्दस्य रजशब्देन अव्ययी भावः इति। साकल्यार्थे सः इति यः शब्दः वर्तते अव्ययरूपः, तस्य रजस् इत्यनेन तत्र अव्ययीभावसमासः भवति इत्यर्थः। यथा तत्र सः इति अव्ययस्य साकल्यार्थे तृण इत्यनेन सह अस्माभिः तत्र अव्ययीभावसमासः कृतः आसीत् तद्वत्। ततः तत्र सः इत्यस्य स्थाने स इति आदेशः अपि कृतः आसीत्, भवन्तः स्मरेयुः। तदर्थं सूत्रं तस्मिन्नेव प्रकरणे अस्माभिः पठितम् आसीत् अव्ययीभावे च काले। तदेव अत्र कथयन्नस्ति अग्रे व्याख्याता इति सः शब्दस्य स्वभावः। सः इत्यस्य स इति आयाति। किं लब्धं तर्हि एतावता सरजस्। रजः इत्यत्र रजस् इति शब्दः वर्तते खलु। सरजस् ततः अच्। सरजस् समीचीनम्। अच् निपात्यते, सूत्रे पाठबलात् निपात्यते। अतः सरजस् सरजसा अव्ययीभावसंज्ञा अस्य वर्तते। अतः अव्ययीभावात् अस्य नपुंसकसंज्ञा अपि अस्ति एव। ततः तत्र नाव्ययीभावादतों तु पञ्चम्याः इत्यनेन अव्ययादाप्सुपः इत्यनेन प्राप्यमाणः सुब्लुक् बाध्यते। ततः सुस्थाने अम् इति भावः क्रियते। ततः सरजसम् इति प्रयोगः सिद्ध्यति। अत्र युज्यते, पूर्वं तु न युज्यते। कथयति अव्ययीभावः, मूले उक्तं खलु अव्ययीभावः इति। कथं तत्र नाम अत्र अव्ययीभाव एव आश्रयणीयम् इति कुतः चेत् व्याख्या कथयति भाष्ये तथा वचनात् अव्ययीभावस्य ग्रहणम् इति भावः भाष्ये उक्तं वर्तते। किं सः रजसा सरजसम् इति तत्र भाष्ये तत्र पूर्वम् आरम्भः कृतः वर्तते। ततः अव्ययीभावः नाम अत्र भवन्तः स्मरन्तु, पूर्वमस्माभिः त्रयः शब्दाः पठिताः बहुव्रीहिसमासस्थाः। ततः परं भाष्यकारेण उक्तं खलु नाम ततः परे 11 द्वन्द्वाः। ते 11 अस्माभिः पठिताः सर्वेपि। के ते स्त्रीपुंस धेन्वनुडुः ऋक्साम वाङ्मनस अक्षिभ्रुव दारगव उर्वष्ठीव पदष्ठीव नक्तन्दिव रात्रिन्दिव अहर्दिव। एतावन्तः 11 शब्दाः द्वन्द्वस्थाः समाप्ताः। ततः अग्रे तत्र भाष्यकारेण उच्यते ततः अव्ययीभावः नाम ततः अनन्तरम् अस्मिन् शब्दे अव्ययीभावसमासः वर्तते। अतः भाष्यप्रामाण्यात् तत्र अव्ययीभावः एव आश्रीयते। समीचीनम्। अग्रे भाष्ये कथयति भाष्यकारः ततस्तत्पुरुषः। अग्रे तत्पुरुषसमासस्य उदाहरणं भवद्भिः अग्रिमे शब्दे तत्र ज्ञातव्यं वर्तते इति। तत्पुरुषस्य उदाहरणमस्ति इति जानन्तु इति भाष्यकारेण तत्र स्पष्टतया उक्तं वर्तते। तद्विषये अत्रापि कथयिष्यति एषः। शब्दं पश्यामः। अग्रिमः शब्दः कः वर्तते इति चेत् अग्रिमः शब्दः भवति निःश्रेयस इति। निःश्रेयस इत्यत्र कथं विग्रहः कर्तव्यः इति चेत् निश्चितं श्रेयः निःश्रेयसं
भाष्ये उक्तमस्ति अत्र तत्पुरुषः वर्तते, अतः तत्पुरुषं मनसि कृत्य कथयन्नस्ति एषः, विग्रहं प्रदर्शयन्नस्ति। मूले पश्यन्तु, निश्चितं श्रेयः निःश्रेयसम् इति व्याख्याता कथयन्नस्ति। कर्मधारयात् अच्, निश्चितं श्रेयः इत्यत्र निश्चितम् इति श्रेयः इत्यस्य पदस्य विशेषणं भवति। अतः विशेषणं विशेष्येण बहुलम् इत्यनेन सूत्रेण तत्र विशेषणतत्पुरुषसमासः भवति, कर्मधारयभेदविशेषः एव सः। अतः तत्र निश्चितम् इत्यस्मिन् अर्थे निर् इति तत्र उपयुज्यते। तस्य विसर्गत्वं, सत्वं, श्चुत्वं तत्र नैव। श्चुत्वाय अवसरः अस्ति वा? नाम निर् इत्यत्र रेफस्य विसर्गः। निःश्रेयस इति इत्येव। अग्रे श्चुत्वादिकमत्र न भवति, भवति चेदपि तत्र विकल्पव्यवस्था सन्धिप्रकरणे द्रष्टुं शक्यते। भवतु, निर् इत्यत्र रेफस्य विसर्गः, ततः निःश्रेयस् इति लभ्यते। निःश्रेयस् इत्यवस्थायां तत्र कर्मधारयात् अच्, नाम अच् इति निपात्यते सूत्रात्, निःश्रेयस इति आयाति। ततः तत्र सुप्रत्ययः तस्य स्थाने अम् पूर्वरूपादिकं कृत्वा निःश्रेयसम् इति भवति। निःश्रेयसम् इति पदं यस्य कृते प्रयुक्तं वर्तते प्रकृते, तन्नपुंसकलिङ्गे यदि वर्तते तर्हि अस्यापि नपुंसकलिङ्गत्वं भवति। तच्च प्रकृते श्रेयः इति वर्तते एव खलु। अतः पर्वल्लिङ्गं द्वन्द्वतत्पुरुषयोः इति निश्चितं श्रेयः इति खलु उच्यते। अतः श्रेयः इति नपुंसकलिङ्गे भवति इति कृत्वा निःश्रेयसम् इत्येव उच्यते, न तु निःश्रेयसः इति। अग्रे कथितवान् मूले किं? तत्पुरुष एव, नाम तत्पुरुषे एव इति। कुतः? भाष्यादिति भावः, भाष्ये तथा उक्तम् इत्यतः। भाष्यस्य च पङ्क्तिः मया पूर्वमेव पठिता, तत्र विग्रहः अपि एवमेव दर्शितः। निश्चितं श्रेयः निःश्रेयसम् इति। समीचीनम्। अग्रे कथयति, नेह, मूले उक्तवान् खलु, नेह नाम इह न, इह अर्थात् अत्र, अत्र न, क्व न निःश्रेयान् पुरुषः इति। व्याख्याता कथयति, निश्चितं श्रेयः यस्य इति बहुव्रीहित्वान् अच् इति भावः। प्रकृते बहुव्रीहिसमासः वर्तते, अतः अच् न वा? अच् नास्ति यदि तर्हि पुरुषः इति तत्र अन्यपदार्थः भवति, तदनुसारं निःश्रेयस् इति शब्दस्य तत्र लिङ्गं भवति। निःश्रेयस् सु, यथा पुल्लिङ्गे श्रेयान् शब्दः साध्यते, तद्वद् प्रकृते निःश्रेयान् इति शब्दः सिद्ध्यति। निःश्रेयस् सु, उपदः दीर्घः, निःश्रेयास् सु, नुमागमः, निःश्रेयानस् सु, सोर्लोपः, ततः तत्र सकारस्य संयोगान्तलोपः, निःश्रेयान् इत्येव अवशिष्यते। सर्वापि प्रक्रिया शब्दाधिकारप्रकरणे अस्माभिः पठिता वर्तते सूक्ष्मतया। अस्तु, अग्रे कथयति, ईयसश्च इति निषेधान्न कपु इति। बहुव्रीहिः अस्ति, क्व? निःश्रेयान् इत्यत्र ईयसुन् प्रत्ययः प्रकृते वर्तते तत्र निःश्रेयस् इति शब्दे। अतः ईयसुन्नन्तात् प्रकृते ईयसश्च इत्यनेन कप् प्रत्ययः न भवति। सः निषेधः बहुव्रीहिसमासे अस्माभिः पठितः, अतः अयमपि विषयः परिचितः अस्ति अस्माकं। समीचीनम्। अग्रे कथयति किं? पुरुषायुष, अग्रिमः शब्दः मूले अस्ति।
पुरुषायुष इति। तस्य शब्दस्य विषये भाष्यकारेण उक्तं ततः षष्ठी समासः। पुरुषायुष इति शब्दे षष्ठी समासः वक्तव्यः कथयति अग्रे। षष्ठी समासात् अजिति भाष्यम् इति। एवं खलु। तत्र भाष्ये विग्रहः अपि प्रदर्शितः। पुरुषस्य आयुः पुरुषायुषम् इति। षष्ठीसमासः पुरुषस्य आयुस् सु समासः षष्ठी इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुक् पुरुष आयुस् मेलनेन पुरुषायुस् तत्र सकारस्य षत्वं भवति पुरुषायुष। ततश्च तत्र विद्यमानः यः ततश्च इति अच इति समासान्तः प्रत्ययः विद्यमानेन सूत्रेण यत् सूत्रम् अस्माभिः पठ्यमानं वर्तते। अतः पुरुषायुष पुरुषायुषा सु तस्य स्थाने अम् पूर्वरूपं पुरुषायुषम् इति सिद्ध्यति। कुतः आयुष इति शब्दः नपुंसकलिङ्गे भवति। अतः परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः तत्पुरुषसमासश्च अत्र वर्तते एव। समीचीनं। मूले किं कथयति अग्रे ततो द्विगुः इति भाष्ये उक्तं। भाष्ये उक्तमस्ति ततः भाष्ये उक्तं वर्तते ततो द्विगु इति उक्तं वर्तते। द्विवचनान्ततया तत्र द्विगुशब्दस्य द्विवचनम् उक्तं वर्तते भाष्ये। एतेन तु एकवचनमेव लिखितं मूले। यद्यपि एकवचनेनापि स्पष्टता भवति अग्रिमप्रयोगद्वये इतोपि तत्र द्विगु तत्पुरुषसमासः वर्तते इति। भाष्ये तु द्विगु इति द्विवचनत्वम् उक्तं। नाम इतः अग्रे यत् शब्दद्वयं पठितं तत्र द्विगुसमासः वर्तते इत्यर्थः। तर्हि किं तत् शब्दद्वयम् अग्रे पठितं वर्तते सूत्रे ज्यायुष इति एकं त्र्यायुष इति चापरम्। इति चापरः शब्दः तत्र पठितः अथवा शब्दस्वरूपं पठितम् अस्तु। कथयति भाष्यवाक्यमिदं नाम ततो द्विगुः इति मूले यदुक्तं तद् भाष्यवाक्यं। परन्तु भाष्ये द्विवचनान्ततया पठितम् अस्ति यद् मया दृश्यमानं वर्तते। अस्तु। तेन बहु तत्र हानिः नास्ति। एकवचनत्वेन पाठे सत्यपि असिद्धान्तः प्रसक्तः भवति इति नास्ति। यतः स्वयमेव उदाहरणद्वयानन्तरं तत्र अग्रिमां व्यवस्थां वदिष्यति। भाष्ये यद् अग्रिमानां शब्दानां विषये यद् उक्तं वर्तते तद्वदिष्यति। भवतु नाम। तर्हि कथयति अग्रे ज्यायुषं त्र्यायुषम् इति उदाहरणद्वयं प्रादात्। कथं विग्रहः? एकस्य विग्रहः ज्ञातश्चेत् अपरस्यापि स्फुटः भविष्यति विग्रहः। तत्र विग्रहं प्रस्तौति। कथयति द्वयोः आयुषोः समाहारः इति द्व्यायुषम् इत्यत्र त्र्यायुषम् इत्यत्र त्रयाणाम् आयुषान् समाहारः इति विग्रहः। भिन्नं भिन्नम् आयुः भवति खलु। अस्माकं जीवनस्य एकम् आयुः इति चिन्तयन्तु। अस्माकं स्वाध्यायस्य एकम् आयुः नाम मया कदा स्वाध्यायः आरब्धः कति वर्षाणि जातानि। समीचीनम्। अस्माकं वृत्तेः कश्चन आयुः। मया अत्र उद्योगः आरब्धः अत्र आजीविका आरब्धा ततः आरभ्य एतावत्पर्यन्तम् एतावान् कालः मम आजीविकायाः अथवा उद्योगस्य जातः। एवं रीत्या वयं द्वयोः आयुषोः वा त्रयाणाम् आयुषां वा तत्र समाहारे प्रयोगम् एतयोः तत्र रूपयोः प्रयोगं कर्तुं शक्नुमः। अतः द्वयोः आयुषोः समाहारः इति त्रयाणाम् आयुषां समाहारः इति च विग्रहः इत्युच्यते। तर्हि द्वयोः आयुषोः इत्यत्र कथम् अलौकिकविग्रहः? द्वि औ आयुष
औ यद्यपि आयुष् इत्यत्र मूले आयुस् इत्येव भवति, औणादिकः प्रत्ययः तत्र भवति, तस्य स भवति, परन्तु ततः परं षत्वविधानानन्तरम् आयुष् इत्येव लभ्यते। अतः द्वि आयुष् इति लभ्यते सुब्लुकः परं। द्वि आयुष यण् भवति, द्व्यायुष्, ततः समासान्तः अच्, द्व्यायुषा, समाहारः आश्रितः इति कृत्वा सु अं पूर्वरूपं द्व्यायुषम् इति भवति। एवमेव त्रि आयुष त्र्यायुष, त्र्यायुषम् इति भवति। कथयति अग्रे, तद्धितार्थे इति द्विगोः अच्, नाम तद्धितार्थोत्तरपदसमाहारे च इत्यनेन अत्र समाहारद्विगुः क्रियते। समाहारद्विगौ अत्र अच् प्रत्ययः, समाहारद्विगौ अत्र अच् प्रत्ययः निपात्यते इत्यर्थः। समीचीनम्। अग्रे अत्र केचन शब्दाः सन्ति अवशिष्टाः, तेषां विचारणं सिद्धिः अस्माभिः अग्रे करिष्यते। तत्र द्वन्द्व समासस्थः एकः शब्दः तत्र अग्रे पठिष्यते, ऋग्यजुष इति। ततः समानाधिकरणाः केचन शब्दाः अन्ते विद्यमानाः, जातोक्ष महोक्ष वृद्धोक्ष इति त्रयः शब्दाः अग्रे पठिष्यन्ते। तांस्तु शब्दान् वयम् अग्रिमे पाठे पठिष्यामः। अद्य एतावदेव पठित्वा वयम् अस्य पाठस्य अत्रैव उपसंहारं कुर्मः। इत्येवञ्च सर्वसमासान्तप्रकरणस्य अयं पञ्चमः पाठः अपि सम्पन्नतां याति। मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।